नमो नमः। मम नाम शिवानी झा अस्ति। स्वागत करती हूँ आप सभी का हमारे एनसीईआरटी के इंटरैक्टिव सेशन में। इस वक्त आप सभी हमसे जुड़ चुके हैं पीएम ई विद्या के चैनल नंबर 10 पर। जी हाँ, इसके अलावा भी कई माध्यम हैं जिनके ज़रिए आप हमसे कुछ देर बाद जुड़ सकते हैं। वो कैसे? तो हमारा ऑफिशियल यूट्यूब चैनल्स हैं, इनके माध्यम से भी आप सभी हमें देख सकते हैं, जो कि एनसीईआरटी ऑफिशियल है और साथ ही एनसीईआरटी पीएम ई विद्या क्लास 10 है। अब आज के पूरे टॉपिक के बारे में बताने से पहले मैं चाहूँगी कि आप लोग अपनी स्क्रीन पर देखें, क्योंकि आज का इंट्रोडक्शन मैं आप सभी को बिल्कुल उसी संस्कृत में देना चाहूँगी। मम प्रियासः छात्रः छात्रयश्च नमो नमः। दशम कक्षायाः शेमुषी इति संस्कृत पाठ्यपुस्तकस्य शिक्षणे भवतां भवतीनां च हार्दं स्वागतम् रामि। जी हाँ, आज का हमारा ये सत्र बहुत ही खास है, क्योंकि आज हम संस्कृत का पाठ पढ़ाने वाले आप सभी बच्चों को, और कक्षा 10 के जितने भी बच्चे हैं आप सभी हमारे साथ जुड़ सकते हैं इस पूरे संस्कृत के सत्र के लिए। और इस पूरे पाठ को जो आज हमें पढ़ाने वाले हैं उन सर से भी आप सभी को हम तारुफ करा देते हैं, उनका परिचय करा देते हैं। तो चलिए फिर, आज हमारे साथ जुड़ चुके हैं विशेषज्ञ डॉक्टर वाचस्पति नाथ झा मणि। सर, बहुत बहुत स्वागत है। नमो नमः। नमो नमः। आप सभी दर्शकों को बताना चाहेंगे कि सर सहायक आचार्य हैं भाषा शिक्षा विभाग एनसीईआरटी से, और आज का जो ये विषय है जो मैंने आप सभी को बताया, इसके बारे में सर हमें पढ़ाने वाले हैं। विषय है भूकंप विभीषिका। आखिर भूकंप विभीषिका होता क्या है? चलिए फिर सबसे पहले जानेंगे हम सर से। तो मैं चाहूँगी कि झा महोदया आप हमें ये बताएं कि अस्य भूकंप विभीषिका इति पाठस्य कः अर्थ भवति। समीचीनं, बहु समीचीनः प्रश्नः अस्ति भवत्याः। भवतां भवतीनां च समेषां छात्राणां स्वागतं व्याहरामि। सर्वप्रथमं भवद्भ्यः सर्वेभ्यः नमो नमः। भवन्तः सर्वे कुशलिनः भविष्यन्ति तावत्। अस्तु, भूकंप विभीषिका इति शब्दस्य कः अर्थः? भूनां भवति पृथिवी, कंपनं नाम तत्र तु दोलनं, विभीषिका इत्यस्य नाम भवति तत्र तु भयं। वस्तुतः भूकंपस्य विभीषिका अत्र षष्ठी तत्पुरुष समासः, तत्र तु षष्ठी तत्पुरुष समासः। भूकंप विभीषिका अर्थात भूकंप भयं। भूकंपस्य अर्थात भूमेः कंपनस्य, विभीषिका अर्थात त्रासः, भयं। भूकंप विभीषिका इति पदस्य अर्थो भवति भूकंपात् उत्पन्नं यद्भयं तद्भयं भूकंप विभीषिका नाम्ना अवबुध्यते। तो झा महोदय, मेरा अगला प्रश्न आपसे ये रहेगा कि अस्मिन् पाठे के विषयाः छात्राणाम् अधिगमाय वर्णिताः सन्ति। समीचीनम्। एषः यः पाठः अस्ति तस्य नाम अस्ति भूकंप विभीषिका इति। वस्तुतः पाठेऽस्मिन् चतुर्णां विषयाणां वर्णनं कृतम् अस्ति। वस्तुतः अयं पाठः चतुर्षु भागेषु विभक्तः अस्ति। तत्र तु प्रथमे भागे गुज्जर प्रान्ते, तत्र गुजरात प्रान्ते 2001 तमे वर्षे यद् भूकंपम् अभवत् तस्मिन् विषये निगदितम् अस्ति। अनन्तरं कश्मीर प्रान्ते यद् भूकंपम् अभवत् तस्मिन् विषये निगदितम् अस्ति। भूकंपस्य विषये वा भूकंप विभीषिकायाः विषये वैज्ञानिकाः किं कथयन्ति तस्मिन् विषये निगदितम् अस्ति। अनन्तरं वस्तुतः क्षितिजलपावक गगन समीरादीनां सन्तुलनं केन प्रकारेण विधातव्यम्, एषां चतुर्णां विषयाणां विषये पाठेऽस्मिन् निगदितम् अस्ति। वस्तुतः प्रस्तुतः पाठः अस्माकं वातावरणे संभाव्यमान प्रकारेषु अन्यतमां भूकंपस्य विभीषिकां द्योतयति। प्रकृतौ जायमानाः आपदः भयावह प्रलयं समुत्पाद्य मानव जीवनं संत्रासयन्ति। ताभिः प्राणिनां सुखमयं जीवनं दुःखमयं संजायते। एतासु प्रमुखाः सन्ति झञ्झावातः, भूकंपनं, जलोप्लवः, अतिवृष्टिः, अनावृष्टिः, शिलास्खलनं, भूविदारणं,
ज्वालामुख स्फोटः इत्यादयः। अत्र पाठे भूकंप विषये चिन्तनं विहितं यत् आपत्काले विपन्नतां त्यक्त्वा साहसेन यत्नं कुर्मश्चेत् दारुणविभीषिकातः संरक्षिता भवामः। वस्तुतः जानन्ते भवन्तः छात्राः, अस्माकं वातावरणे संभाव्यमान प्रकोपेषु यः प्रकोपः अन्यतमः, तेषु प्रकोपेषु भूकंपस्य प्रकोपः वा भूकंपस्य विभीषिका अन्यतमा विभीषिका अस्ति। प्रकृतौ जायमानः यः आपदः भयावहः भवति, भयावह प्रलयं समुत्पादयति, येन मानवानां जीवनं संत्रासिताः भवन्ति। ताभिः प्राणिनां यद् जीवनं वर्तते, मानवानां यद् जीवनं वर्तते, तद् जीवनं दुःखमयं संजायते। एतासु प्रमुखाः सन्ति, एतासु विभीषिकासु प्रमुखाः याः विभीषिकाः सन्ति तासां नामानि सन्ति झञ्झावातः, भूकम्पनं, जलोप्लवः, अतिवृष्टिः, अनावृष्टिः, शिलास्खलनं, भूविदारणं, ज्वालामुख विस्फोटश्च। अत्र पाठे भूकंप विषये चिन्तनं विहितम् अस्ति। आपत्काले यदा भूकम्पनं भवति वा झञ्झावातः भवति वा जलोप्लवः भवति वा अतिवृष्टिः भवति वा अनावृष्टिः भवति, तदा आपत्कालः जायते। तस्मिन् खलु आपत्काले विपन्नतां त्यक्त्वा साहसेन धैर्येण यदि वयं यत्नं कुर्मश्चेत् दारुणविभीषिकातः संरक्षिताः भवामः। इदानीं पाठे चलामः वयम्। 1920 ख्रीष्टाब्दे तत्र 2001 ईस्वीये वर्षे गणतन्त्रदिवस पर्वणि यदा समग्रमपि भारतराष्ट्रं नृत्य गीतवादित्राणाम् उल्लासे मग्नम् आसीत्, तदा कस्मादेव गुज्जरराज्यं पर्याकुलं विपर्यस्तं क्रन्दनविकलं विपन्नं च जातम्। 1920 ख्रीष्टाब्दे 2000 वर्षे गणतन्त्र दिवसस्य पर्वणि यदा गणतन्त्र दिवसस्य आयोजनं संपूर्णे गुज्जर प्रान्ते, गुजरात प्रान्ते संपूर्णे भारतवर्षे भवति स्म। भारत राष्ट्रं तत्र तु संपूर्णं राष्ट्रं नृत्य गीत वादित्राणाम् उल्लासे मग्नम् आसीत्। सर्वे जनाः मग्नाः आसन्। तदा कस्मादेव गुज्जर राज्यं पर्याकुलं, पर्याकुलम् इति अर्थो भवति, इति शब्दस्य अर्थो भवति परितः व्याकुलम्, अति व्याकुलं। तत्रत्याः ये जनाः अति व्याकुलाः अभवन्। विपर्यस्तम् अर्थात् अस्तव्यस्तं, क्रन्दन विकलं, क्रन्दन ध्वनियुक्तं, विपन्नम् अर्थात् विपत्ति युक्तं जातं। भूकंपस्य दारुण विभीषिका समस्तमपि गुज्जर क्षेत्रं विशेषेण च कच्छ जनपदं ध्वंसावशेषेषु परिवर्तितवती। भूकंपस्य दारुण विभीषिका समस्तमपि गुज्जर क्षेत्रं, गुज्जर प्रान्तं, संपूर्णं गुज्जर प्रान्तं, समस्तं गुज्जर प्रान्तं, तत्र विशेषेण कच्छ नामकं जनपदम् अस्ति। तत्र कच्छ जनपदं, तस्मिन् खलु कच्छ जनपदं ध्वंसावशेषेषु परिवर्तितवती। या च विभीषिका आसीत् भूकंपस्य विभीषिका, सा विभीषिका संपूर्णं खलु कच्छ जनपदं ध्वंसावशेषेषु परिवर्तनं कृतवती, परिवर्तितवती। भूकंपस्य केन्द्रभूतं भुजनगरं तु मृत्तिका क्रीडनकमिव खण्ड खण्डं जातं। वस्तुतः यत्र भूकंप विभीषिकायाः केन्द्रम् आसीत् तस्य स्थानस्य नाम अस्ति भुजनगरम्। भुजनगरं तु मृत्तिका क्रीडनकमिव, मिट्टी का खिलौना इति। मृत्तिका क्रीडनकं यदा उपरितः नीचे पतति
तदा तु विभिन्नेषु खण्डेषु विभक्ताः भवन्ति। तद्वदेव भुजनगरं मृत्तिका क्रीडनकम् इव तत्र तु खण्डं जातं। बहुभूमानि भवनानि क्षणेनैव धारासायिनी जातानि। वस्तुतः तस्मिन् खलु भुजनगरे वा कच्छ जनपदे यानि च भवनानि आसन् तानि सर्वाणि भवनानि तत्र तु क्षणमात्रेणैव धारासायिनी तत्र तु धरायां समागतानि जातानि। उत्खाताः विद्युद्दीपस्तम्भाः तत्र मार्गेषु ये विद्युद्दीपाः भवन्ति ते विद्युद्दीपाः पतिताः उत्खाताः अभवन्। अनन्तरं विशीर्णाः गृहसोपानमार्गाः। वस्तुतः गृहेषु सोपानमार्गः यद् भवति सीढी यद् भवति तत्तु विशीर्णाः अभवत्। अनन्तरम् अस्ति फालद्वये विभक्ता भूमिः। वस्तुतः या च भूमिः आसीत् भुजनगरस्य कच्छ जनपदस्य फाल इति भवति तत्र तु विभक्तः, तत्र तु भागद्वये विभक्तः। फालद्वये अर्थात् भागद्वये विभक्तः। भूमिगर्भादुपरि निस्सरन्तीभिः दुर्बारजलधाराभिः महाप्लावनदृश्यम् उपस्थितं। वस्तुतः भूमिगर्भात् उपरि जलधारा आगच्छति, तेन तु सम्पूर्णं तु भुजनगरं तत्र महाप्लावन दृश्यं तत्र तु उपस्थितं। सहस्रमिताः प्राणिनस्तु क्षणेनैव मृताः। तत्रत्याः ये च जनाः आसन्, तत्रत्याः ये च मानवाः आसन्, छात्राः, ते मानवाः ते जनाः तत्र तु सहस्रमिताः सहस्राधिकाः जनाः प्राणिनः मानवाः पशुपक्षिणः तत्र तु क्षणेनैव एकस्मिन्नैव क्षणे मृताः अभवन्। ध्वस्तभवनेषु सम्पीडिताः सहस्रशो अन्ये सहायतार्थं करुणं क्रन्दन्ति अस्मान्। वस्तुतः यहाँ अत्र अस्ति किं, यानि च भवनानि ध्वस्तानि तेषु भवनेषु मानवाः आसन्। तत्र तु ते मानवाः स्वसहायतार्थं स्वसहयोगार्थं क्रन्दन्ति अस्म, करुणविलापं कुर्वन्ति अस्म। करुणरूपेण तत्र तु ते क्रन्दन्ति अस्म। हा देव, वारं वारं ते तु देवम् स्मरति स्म। हा देव भवान् किं कृतवान्। क्षुत क्षामा कंठाः मृतप्रायाः केचन शिशवस्तु ईश्वर कृपया एव 2-3 दिनानि जीवनं धारितवन्तः। वस्तुतः क्षुत क्षामा इत्यस्य अर्थो भवति बुभुक्षिताः जनाः। बुभुक्षित कंठाः अर्थात् जनानां मुखे तत्र तु कंठेषु न तु जलम् आसीत् न तु भोजनादिकम् आसीत्। तत्र तु भोजनं विना प्रायशः ये जनाः प्रायशः मृताः एव। ते तु मृताः न, परञ्च मृत इव सदृशाः तत्र प्रतीयन्ते अस्म। केचन शिशवस्तु ईश्वर कृपया एव 2-3 दिनानि जीवनं धारितवन्तः। वस्तुतः ईश्वरस्य कृपया एव तेषु भवनेषु तेषु ध्वंस भवनेषु ये च तादृशाः शिशवः बालाः बालिकाः कन्याः आसन् ते भोजनं विना तु जीवनं सम्यक् रूपेण न चलति, परञ्च विभीषिका कारणात् भोजनं विना ते बालाः ते शिशवः ईश्वर कृपया एव 2-3 दिनानि तत्र जीवनं धारितवन्तः। कुत्र तेषु ध्वंस भवनेषु धारितवन्तः। इयमासीत् भैरव विभीषिका कच्छ भूकंपस्य इयं या च भैरव भवति भयंकर। भैरव इति शब्दस्य अर्थो भवति छात्राः भयंकर इति। इयम् आसीत् भैरव विभीषिका, भयंकरी विभीषिका आसीत्। कुत्र कच्छ इति जनपदस्य कच्छ इति जनपदे। कथं भूकंप कारणात् भूकंप विभीषिका कारणात् तत्र तु भयंकरी विभीषिका आसीत्, भयंकर भैरव विभीषिका आसीत्। अनन्तरम् अस्ति 5,200 ख्रीष्टाब्दे तत्र 5,200 ख्रीष्टाब्दे अर्थात् 2005 तमे वर्षे कश्मीर प्रान्ते पाकिस्तान देशे च धरायाः महत् कम्पनं जातम्। अस्माकं देशस्य एकं राज्यम् अस्ति कश्मीर इति, जम्मू कश्मीर अस्ति। तत्र तु कश्मीर मध्ये एवं च सन्निकटे एव
अस्ति देशः अस्ति, तस्य नाम अस्ति पाकिस्तान इति। तत्र महत् कम्पनं जातं। कस्य महत् कम्पनं जातं? धरायाः महत् कम्पनं जातं। महत् कम्पनेन किं भवति? यस्मात् कारणात् लक्षपरिमिताः जनाः अकाल काल कबलिताः अभवन्। वस्तुतः तत्र लक्षपरिमिताः जनाः, वस्तुतः लक्षाधिकाः जनाः, तावत् तु कालः नासीत् तेषां, परञ्च तत्र तु समयात् पूर्व एव ते मृताः अभवन्। पृथिवी कस्मात् प्रकम्पते इति विषये वैज्ञानिकाः कथयन्ति स्म यत् पृथिव्या अन्तर्गर्भे विद्यमानाः बृहत्यः पाषाणशिलाः यदा संघर्षवशात् त्रुटयन्ति तदा जायते भीषणं स्खलनं संस्खलनजन्यं कम्पनं च। वस्तुतः ये च समीचीनं, वस्तुतः ये च वैज्ञानिकाः सन्ति, ये च भूगर्भवैज्ञानिकाः सन्ति, ये च भूकम्पवैज्ञानिकाः सन्ति, ते वैज्ञानिकाः कथयन्ति यत् पृथिव्याः अन्तर्गर्भे विद्यमाना बृहत्यः पाषाणशिला यदा संघर्षवशात् त्रुटयन्ति, यदा परस्पर शिलाखण्डेषु संघर्षः सञ्जायते, संघर्षो भवति, तदा तु खण्डानां तत्र तु खण्डाः त्रुटिताः भवन्ति। तदा किं जायते? भीषणं स्खलनं भवति। पर्वतादीनां तत्र तु स्खलनं भवति, पठारादीनां तत्र तु स्खलनं भवति। स्खलनजन्यं कम्पनं च तत्र तु स्खलनं तु भवत्येव, स्खलनजन्यं तत्र तु कम्पनमपि भवति, दोलनमपि भवति। कस्य दोलनं? चेत् धरायाः दोलनं। कस्य दोलनं? चेत् पृथिव्याः दोलनं। कस्य दोलनं? चेत् भूमेः दोलनं भवति। तदैव भयावह कम्पनं धारायाः उपरितलमागत्य महाकम्पनं जनयति। यदा तु पृथिव्याः गर्भे कम्पनं जायते, पृथिव्याः गर्भे दोलनं जायते, तदा तु पृथिव्याः उपरि भागे भयावह कम्पन कारणात् उपरितलम् आगत्य सः कम्पनः तत्र तु उपरि आगच्छति, उपरि आगत्य महाकम्पनं जनयति। उपरि आगत्य धरायाम् आगत्य तत्र तु महाकम्पनं तत् जनयति, येन महाविनाशदृश्यं समुत्पद्यते। तेन जायते किं? तेन किं भवति? तेन भवति यत् महाविनाशदृश्यं, तत्र भवनानि पतितानि भवन्ति, तत्र नदी जलानि उपरि आगच्छति, समुद्रजलानि उपरि आगच्छति, येन तु विभीषिका जायते, जनाः मृताः भवन्ति, भवनानि खण्डितानि भवन्ति, मार्गाणि फालद्वये विभक्तानि भवन्ति, तत्र तु महाविनाशं समुत्पद्यते। ज्वालामुखपर्वतानां विस्फोटेरपि भूकम्पो जायते इति कथयन्ति भूकम्प विशेषज्ञाः। ये च भूकम्प विशेषज्ञाः सन्ति, ये च भूवैज्ञानिकाः सन्ति, ते कथयन्ति विशेषेण यत् भूकम्पनं तत्र तु शिलाखण्डयोः अस्खलनेनापि जायते, परञ्च ज्वालामुखपर्वतानां विस्फोटेरपि ज्वालामुखीनां तत्र तु विस्फोटः जायते, तदा तु तेनापि तत्र भूकम्पं भवति। पृथिव्याः गर्भे विद्यमानो अग्निर्यदा खनिज मृत्तिका शिलादि संचयनं कथयति तथा तत्सर्वमेव लावारसताम् उपेत्य दुर्वारगत्या धरां पर्वतं च विदार्य बहिर्निष्क्रामति। वस्तुतः परस्परं खनिज मृत्तिका शिलादीनां संचयनं क्वथयति, तथा तत्सर्वमेव लावारसतां प्राप्य उपेत्य तत्र तु दुर्वारगत्या धरां पर्वतं च विदार्य, धरां विदार्य फालद्वये कृत्वा तत्र तु पर्वतं विदार्य अर्थात् फालद्वये कृत्वा बहिर्निष्कति। खनिज पदार्थाः निष्कृताः भवन्ति, निर्गच्छन्ति, अनन्तरं मृत्तिकाः निर्गच्छन्ति, शिलाखण्डानि निर्गच्छन्ति, लावा रसाः निर्गच्छन्ति। धूमभस्मावृतं जायते तदा गगनं। तेन भवति किं? यद् गगनं भवति आकाशः धूमवृत्तैः तत्र तु जायते। सेल्सियस् तापमात्रायाम् 8% लावारसो यदा नदीवेगेन प्रवहति तदा पार्श्वस्थग्रामान् नगराणि च तदुदरे क्षणेनैव समाविशन्ति। वस्तुतः
800 सेल्सियस् तापमान माध्यमेन मात्रायां तत्र तु ते लावारसाः उपरि आगच्छति। ते लावारसाः तत्र ते लावा नदी वेगेन गच्छति। यदा तु नदीषु जलं प्रवहति वेगेन, तद्वदेव लावारसाः उपरि आगत्य वेगेन इतस्ततः गच्छन्ति। तेन भवति कि पार्श्वस्थ ग्रामः तत्सन्निकटे ये च ग्रामाः भवन्ति, यानि च नगराणि भवन्ति, तानि सर्वाणि नगराणि तदुदरे तस्य लावायाः उदरे तत्र क्षणेनैव समाविशन्ति। जी झा महोदय, तो जैसा कि हमारे पास समय अवधि भी काफ़ी कम शेष है, तो हम यहीं पर इसको समाप्त करना चाहेंगे आज के इस पूरे सत्र को। तो मैं आपका धन्यवाद करना चाहूँगी। बहुत बहुत धन्यवाद आपका सर। अस्तु, नमो नमः। नमो नमः। सर्वेभ्यः नमो नमः। केचन अंशाः अवशिष्टाः अपि सन्ति। अस्तु, अग्रिमासु कक्षासु तेषां विषये शिक्षणं नूनमेव भविष्यति। भवद्भ्यः सर्वेभ्यः धन्यवादः। नमो नमः। जी धन्यवाद सर। तो यहाँ पर जितने भी हमारे साथ दर्शक आप सभी जुड़े हुए थे, आप सभी का भी धन्यवाद। और लगता है कि अगर कोई भी प्रश्न आपके अभी भी मन में है तो आप हम तक पहुँच सकते हैं हमारे फ़ोन नंबर और email ID के ज़रिए। फ़ोन नंबर हमारा है 8800440559 और हमारी email ID है dth.class10@ciet.nic.in। तो यहाँ पर अब समाप्त करते हैं हम आज के इस पूरे कार्यक्रम को। आगे आपको बताते हैं कि कौन कौन से आप और भी हमारे सत्र, हमारे कार्यक्रम देख सकते हैं। आप 4 से 5 हमारे ऑनलाइन ट्रेनिंग कार्यक्रम के साथ जुड़ेंगे, जो शीर्षक रहेगा आज मोबाइल उपकरणों और IoT डिवाइस के लिए। और उसके बाद आप सहयोग कार्यक्रम के साथ जुड़ेंगे 5 से 5:30, चैनल नंबर 6 से चैनल नंबर 12 पर, जहां हम आज बात करेंगे डिजिटल डिटॉक्स मेंटेनिंग इमोशनल मेंटल वेलबींग अमंग एडोलसेंट्स। और आखिरी में, क्योंकि शुक्रवार है आज हम नीपा का सत्र आप सभी के लिए लेकर के आएंगे 5:30 से 6:15 और आज का टॉपिक रहेगा लीडिंग स्टूडेंट एम्पावरमेंट एंड स्कूल ट्रांसफॉर्मेशन इन अ GHS इन गोवा। इसी के साथ जाने से पहले मैं आप सभी को एक और घोषणा यहाँ पर बताना चाहूँगी, अनाउंसमेंट आप सभी के लिए। वर्ष 2024-25 के लिए अखिल भारतीय बाल शैक्षिक ई कंटेंट प्रतियोगिता की घोषणा हो चुकी है। यदि आप एक शिक्षक, शिक्षक प्रशिक्षक, छात्र या फिर स्वतंत्र शैक्षिक ई कंटेंट निर्माता हैं, तो आप प्रतियोगिता के लिए अपना सर्वश्रेष्ठ ई कंटेंट भेजने के लिए आमंत्रित हैं। अधिक जानकारी एवं प्रवेश फॉर्म के लिए कृपया CIET की वेबसाइट, जो कि www.ciet.ncert.gov.in है, इस पर आप जा सकते हैं, या फिर स्क्रीन पर दिखाए जा रहे QR कोड को भी स्कैन करके हमारे वेबसाइट तक पहुंच सकते हैं। प्रविष्टियां भेजने की अंतिम तिथि दिसंबर 31, 2024 है। ये कार्यक्रम आप सभी को कैसा लगा तो हमें बताएं। बहुत बहुत धन्यवाद। नमस्कार।